அதே கிருஷ்ணா நான் சித்ரா தருமபுரி மாவட்டம் தென்னாகுரம் நான் ஒரு ஒன் மந்தாக நாராயணம் கற்றுட்ருக்கேன் கோவை பூனா மேடம் தான் எங்களுக்கு சொல்லி தந்துட்டுருக்காங்க எங்கள் குரு அவங்க தான் ரொம்ப நல்லா அழகாக விளக்கமாக எங்களுக்கு புரிகிற மாதிரி எளிய முறையில் எங்களுக்கு சொல்லி தந்துட்ருக்காங்க நான் இப்போது நாராயணத்தில் அஞ்சாவது தசங்கும் சொல்ல போகிறேன் விராட் புருஷன் தோன்றுதல் சாந்திரானந்தா ராகம் किञ्चिदभवदो प्राक् प्राकृतप्रक्षये मायां गुणसांतविकृतौ दिव्याय कदायां लयं नो मृत्युच्च तदा मृदं च समभून्नाग्नो न रात्रिस्थिति शिष्यदा किल परानन्दप्रसात्मना प्रकाशात्मना विश्वं च कार्यं विभो चिल्लीरादिमेषी वैददा निल्लीनदां यायुयु देशां नैव वदन्यसत्यमिवो सत्यात्मनाधिष्ठदां नो चेत् किं कगनप्रसुनचत्रुचां भू भूयो भवत्सम्भव एवं चालविशुतों शिकृसात्मिकां प्रप्राणे द्वयि शुशुभेन त्रिभुवनि भावाय माया स्वयं मायात्कलकालशक्तिरखिलादृष्टं स्वभाव स्वभावीपिष प्रादुर्यभूय गुणान् विकाश्य तस्य शखाय ौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रदानस्वयं जीवोऽस्मिन् कलुनिर्विकल्पम् अवमिकशक्रोस्मिन् अपं तत्त्वं महान् कल्सौ संभृष्टं त्रिगुणैस्तमोदि सुबलं त्रिगुणक्रमात् भवत्प्रेणादधाम् आशात्यवैकारिको भूयस्तैजसादामसौ भवन् आद्यन्द्रियमाणिनो कृद अकृदधिशाकभाष्यस्विनो भग्नीन्द्राच्युतमित्रकान् विदुविधि श्रीरुद्रचारीरका प्रत्यहं हृदि मिलच् चित्त्याख्यवृत्त्यन्विदम् तच्चान्दकरणं विबोधवबलात् सत्वां स एव सृजुज्जत् जादच्चै स जदो दसेन्द्रियर्गणः तत्तामसांसात्पुना तन्मात्रं नभसो मरुदु मरुदुपुरदर्पुरपदे सप्तो निज सप्तो सप्ताव्योमदस सर्विजदविभो तदो मारुतं तस्मात् रूपमदो महोदस रसं तोयं च कन्दं मही एवं माधवपूर्वपूर्वकलनात् आध्यायतनुमान्वितं बोधक्रामीमं त्वमेन भगवान् प्रकाशय ൂതഗണേന്ദ്രിഗണേ വിധോവിധശുക്തിർത്ഗുണസ്തൂനിയൂനയാൻ വിസൻ ശേഷ ശക്തിമുദി കടയൻ ഐരണ്യണ്ടം യ अण्डं दत्कलुपूर्वसृष्टसलिले अधिष्टं सहस्रसमा निर्विन्दन्न कृदसदुर्दश जगद्रूपं व्राडाव्ययं साहस्रैक्रपादमूर्तन् निबह्यर्निश निशेषजीवात्महे निर्वादोऽसी मरुत्पुरादिप सामं त्रयाशिव सर्वमयात् श्रीहरये नमः